गणितगुणमप्रमेयमाद्यम् सकलजगत्स्थितिसंयमादिहेतुम् उपरमपरमं परात्मभूतम् सततमहं प्रणतोऽस्मि रामचन्द्रम् निरवधिसुखमिन्दिराकटाक्षम् क्षपितसुरेन्द्रचतुर्मुखादिदुःखम् नरवरमनिसं नतोऽस्मि वरदमहं वरचापबाणहस्तम् त्रिभुवनकमनीयरूपमीड्यं रविशतपासुरमिहितप्रदानम् शरणदमनिसं सुरागमूले कृतनिलयं रघुनन्दनं प्रपद्ये भवविपिनदवाग्निनामधेयं विपिनदवाग्निनामधेयं भवमुखदैव तदैव तं दयालुं दनुजपतिसहस्रकोटि रवितनया सदृशं हरिं प्रपद्ये अविरतभवभावनातिदूरं भवभावनादिदूरं भवविमुखैर्मुनिभिः सदैव दृश्यम् भवजलधिसुतारणाङ्घ्रिपोतं शरणमहं रघुनन्दनं प्रपद्ये गिरिसगिरिसुता मनोनिवासं गिरिवरधारिण मीहिताभिरामम् सुरवरदनुजेन्द्रसेविताङ्घ्रिं सुरवरदं रघुनायकं प्रपद्ये परधनपरदारवर्जितानाम् परगुणभूतिषु परहितनिरतात्मनां सुसेव्यम् रघुवरमम्बुजलोचनं प्रपद्ये स्मितरुचिरविकासिताननाब्जम् अतिसुलभं सुरराजनीलनीलम् स्थितजलरुहचारुनेत्रसोभम् रघुपतिमी स गुरोर्गुरुं प्रपद्ये हरिकमलज त्वमिह विभासि गुणत्रयानुवृत्तः रविरिव जलपूरितोदपात्रेषु अमरपतिस्तुतिपात्रमीशमीडे रतिपतिशतकोटिसुन्दराङ्गं शतपथगोचरभावनाविदूरं यतिपतिहृदये सदा विभातं रघुपतिमार्तिहरं प्रभुं प्रपद्ये इत्येवं स्तुवतस्तस्य प्रसन्नो भूद्रगूत्तमः भुवाच गच्छ भद्रं ते मम विष्णोः परमं पदम् शृणोति य इदं स्तोत्रं लिखेद्वा नियतः पठेत् स याति मम सारूप्यम् मरणेमस्मृतिं लभेत् इति राघवभाषितं तदा श्रुतवान् हर्षसमाकुलो द्विजः रघुनन्दनसाम्यमास्तितः प्रययो ब्रह्मसुपूजितं पदम्